क्षिपाम्यहं ह्रीं नवनीत समद्भूतं देवानां प्रीतिवर्धनं सद्यः पुष्टिकरं चैवं पात्रे तन्निक्षिपाम्यहं ह्रीं कुशमूले स्थितो ब्रह्मा कुशमध्ये जनार्दन कुसागरे शङ्करो देवः तेन नश्यन्तु पातकमः। 3 વાર રીમ બોલવાનું છે, હલાવતા જવાનું 3 વાર રીમ બોલવાનું છે અને પછી સ્વાહા એમ બોલીને હાથમાં લઈને પી જવા છે બહાર, ને તો પછી એને સૂંઘી લેવાનું. જમના હાથમાં લઈ લો. પંચામૃતમ મયા નીતમ સ્નાનાર્થમ પ્રતિગૃહ્યતામ ह्रीं महाविष्णवे नमः पंचामृत स्नानं समर्पयामि पंचामृत स्नानं शुद्धोदक स्नानं समर्पयामि. 5 વાર થઈ. अचल संबुधं चंदन गुरु शंभवं चंदनं देवदेवेश स्नानार्थं प्रतिगृह्यताम महाविष्णवे नमः गंधोदक स्नानं समर्पयामि. अथ पानी चमची ले लो, भरी लो चमची. ભગવાનને તિલક કરતા. हाँ स्वस्ति ह्रीं सर्वभूषादिके सौम्ये लोकलज्जा निवारणे मयोपपादिते तुभ्यं वाससी प्रतिगृह्यताम ह्रीं महाविष्णवे नमः वस्त्रं समर्पयामि. एक चमची जल थाळीમાં મૂકી દેવું. વસ્ત્રાંતે આચમન્યં પ્રિયતાનમ મમઃ. ओम ह्रीं नवभिस्तन्दुव्यक्तं त्रिगुणं देवतामयोपवीतं मया दत्तगृहाणं परमेश्वर ह्रीं महाविष्णवे नमः अज्ञोपवीतं समर्पयामि. 1 ચમચી જલ મૂકી દો પહેલા થાળીમાં. અજ્ઞોપવીતાંતે આચમન્યં સમર્પયામિ. ह्रीं श्रीखण्डनं चन्दनं दिव्यगन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठचन्दनं प्रतिगृह्यताम ह्रीं महाविष्णवे नमः गन्धं समर्पयामि. ह्रीं अक्षताक्ष सुरश्रेष्ठ कुङ्कुमाक्तः सुशोभिता मया निवेदिता भक्त्या गृहाणं परमेश्वर ह्रीं महाविष्णवे नमः अक्षतानं समर्पयामि. ह्रीं माल्यादिनी सुगन्धिनी मालत्यादिनी वै प्रभो मया नित्तानि पुष्पाणि गृहाणं परमेश्वर ह्रीं महाविष्णवे नमः पुष्पाणि समर्पयामि. तुलसी चढ़ाओ भगवान ने. ह्रीं तुलसी हेम रूपामं च रत्नरूपं च मञ्जरीं भवमोक्षप्रदां तुभ्यं वा अर्पयामि हरिप्रियाम. ह्रीं महाविष्णवे नमः तुलसीदलानि समर्पयामि. ह्रीं महाविष्णवे नमः ह्रीं मत्स्याय नमः ह्रीं कुर्माय नमः ह्रीं महराय नमः ह्रीं नरसिंहाय नमः ह्रीं वामनाय नमः ह्रीं परशुरामाय नमः ह्रीं रामचन्द्राय नमः ह्रीं कृष्णाय नमः ह्रीं बुद्धाय नमः ह्रीं कल्किने नमः ह्रीं पितृस्वरूपिणे भगवान् जनार्दन वासुदेवाय नमः.